शुक्लांबरधरं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। यश्चिद्विरतवक्त्राद्याः पारिषद्या परश्शतं विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रयेत्। गोविन्द गोविन्द गोविन्द। अस्य श्री भगवतो महापुरुषस्य विष्णोराज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः विधीयपरार्थे श्री श्वेतवराहकल्पे वैवस्वतमन्वन्तरे अष्टाविंशतमे कलियुगे प्रथमपादे जम्बूद्वीपे भारतवर्षे भरतखण्डे शकाब्दे मेरोर्दक्षिणदिग्भागे कृष्णा कावेर्योर्मध्यदेशे आदिवराहक्षेत्रे सुवर्णमुखरी उत्तरदिग्भागे पद्मसरोवरी तीर्थसमीपे शुकपुर्यग्रहारे वर्तमाने व्यावहारिकचान्द्रमानेन प्रभवादि षष्ठिश्री विजयाभ्युदय नाम संवत्सराणामध्ये मंगलकरशोभकृतनाम संवत्सरे दक्षिणायने शरदृतु कार्तीकमासे कृष्णपक्षे चतुर्दश्यां शुभतिथौ वासरः इंदुवासरयुक्तायां विशाखा नक्षत्रयुक्तायां श्रीविष्णुयोग श्रीविष्णुकरण शुभयोग शुभकरण एवं गुण विशेषण विशिष्टायाम् अस्यां शुभतिथौ श्री भगवदाज्ञया भगवत्प्रीत्यर्थं श्रीमन्नारायण प्रीत्यर्थं अस्य देवदेवस्य भगवतो वासुदेवस्य श्रियपदे पुरुषोत्तमस्य अगणितानेक कल्याण गुणगणैकदानस्य अपार कारुण्य सौशील्य सौहार्द सौंदर्य वात्सल्य ऐश्वर्य महोदधे जगत्रक्षणार्थम् अवतीर्णस्य श्री श्रीनिवास स्वामिनः दिव्यमहर्ष्याः जगत्कारणभूतायाः श्री पद्मावती नायक्याः प्रीत्यर्थं राजराष्ट्राभिवृद्ध्यर्थम् अस्य यजमानस्य गोत्रोद्भवस्य మీ యొక్క గోత్రము మీ పేరు ఇంట్లో పెద్దవాళ్ళు ఉంటే తల్లిదండ్రుల పేర్లంతా స్మరించుకోండి. లేదంటే మీ పేరు మీ భార్య పేరు మీ పిల్లల పేర్లు అన్నీ కూడా ఒకసారి స్మరించుకోండి. ఉంగ పేరు నక్షత్రం గోత్రం ఎలా స్మరణ పనికోంగో. మమ చెప్పండి. మమ క్షేమ స్థైర్య ధైర్య వీర్య విజయ అభయ ఆయు ఆరోగ్య ఐశ్వర్య అభివృద్ధ్యర్థం ధర్మ అర్థ కామ మోక్ష చతుర్విధ ఫల పురుషార్థ సిద్ధ్యర్థం ధన కనక వస్తు వాహనాభివృద్ధ్యర్థం మహాలక్ష్మ్యాః పరిపూర్ణ కటాక్ష సిద్ధ్యర్థం ప్రాప్తిత లక్ష్మీ చిరకాల సంరక్షణార్థం అప్రాప్తిత లక్ష్మీ ప్రాప్త్యర్థం మమ. మీరు ఏ కోరిక అయితే అమ్మవారికి ఈ కళ్యాణోత్సవాన్ని ఏ కోరికతో అయితే సంకల్పించి చేస్తున్నారో ఆ యొక్క కోరికను ఒక్కసారి అమ్మవారికి వినించుకోండి. స్వామి అమ్మవారులకు எதனால நீங்கள் இந்த கல்யாணோற்சவத்தை பண்ணுறீங்களோ அந்த विज्ञापन பண்ணி அத கோரிக்கை வந்து விஞ்ஞாபனம் பண்ணிக்கோங்க. जिस कामना के लिए आप ये कल्याणोत्सव कर रही है उस कामना को एक बार विज्ञापन कीजिए. मम चपंडी. मम मनोभीष्ट फल सिद्ध्यर्थम श्री अलर्मेल मंगा समेत श्रीनिवास स्वामिनः नित्य कल्याण महोत्सवम् आचार्य अनेन सहायेन कारयिष्ये. ఒకసారి భగవద్ధ్యానం చేయండి. అలమేలమంగ వరద గోవిందాకు భగవతో బలేన.
अनन्तमादेव जनाः विश्व आयवः जातवेदः पवित्रवत् पवित्रेण पुनाहिमा पुत्रेण ते पदीच्यते अग्ने क्रत्वा क्रतोकं रणो यत्ते पवित्रमच्यसि अग्ने विदधमन्तरा ब्रह्मतेन मणीमहे भ्यान् देव सवितः पवित्रेण सवेन च इदं ब्रह्म पुनीमहे देवी पुनति देव्यागात् यस्यै भक्तिस्तनुवो वेदपृष्ठाः यामनन्दस्य धामाज्येषु यज्ञस्यामपदयोरेणा वैश्वानरोहत्यभिर्मापनातु पादप्राणेन शिरोमयो भोः रामा पृथिवीपगताभिजोभिः गोदावरी यज्ञे मा पुनीता विदस्त्रिभिः परशिष्ठैर्देवमन्मभिः चक्षैः पुनाहिमा तेन देवा अपुनता तेनापो दिव्यङ्गसः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे पावमानिरध्येते विसंहृतकमरसम् सात्मकं सपोतमश्नाति मातरिस्वना पावमानीर्य अध्येते विसंहृतकवरसम् आत्मै सरस्वती दुहे ेनको षट्भिर्मधूदका पावमाने स्वस्य यनेः काव्यमगस्वतीः स्तम्भतोरसः ब्राह्मणेषु मृतको हिता पावमानेर्दिशन्तु नः कपथो कामान् समर्थयन्तु नः देवैर्देवैः समाभृताः पावमाने स्वस्य यनेः काव्यहृतश्च्युतः स्तम्भतोरसः ब्राह्मणेषु मृतको हिता तेन देवा पवित्रेण आत्मानं पुनदे सदा तेन सहस्रधारेण पावमान्यः पुनन्तु वा प्राजापत्यं पवित्रम् तदोद्यामकं हिरण्मयम् तेन ब्रह्मविदो वयम् भूतं ब्रह्म पुनीमहे इन्द्रसुनीति सह मा पुनातो स्वस्त्यापरुणः समीच्या नमो राजा प्रमृणाभिः पुनातु मा जातवेदामोर्जकञ्चापनातु भवास्सुवः तच्छंयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतके देवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगातु भेषज सन्नो अस्तु द्विपदे सञ्चतुष्पदे ॐ शान्तिः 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 पर्यग्नेति परे अग्ने करोति सर्वहुतमिति सर्वाहुतं ये वाजेनं
करोति अस्कन्दाय स्कन्दां हि तद् यत् हुतस्य स्कन्दते त्रिः पर्यग्नेति परियज्ञे करोति त्र्यावर्ते हि यज्ञः सो इति रक्षसामपहत्यावित्यपहत्यैः ब्रह्मवादिन इति ब्रह्मवादिनः वदन्ति अन्वारभ्य इत्यनो आरभ्यः वसु न अन्वारभ्य इत्यनो आरभ्य इति मृत्यवे वै एषः नीयते यत् पशुः इति तां नियते अन्वारभेदेत्यनो आरभेद प्रमायुक इति प्रायुकः यजमानात् अधो इति खलु आहो स्वर्गायेति सुवहागाय वै एषः लोकाय नीयते यत् पशुः इति यत् न अन्वारभेदेत्यनो आरभेदात् स्वर्गादिति सुभागात् लोकात् यजमानः हि एतावपाश्रवणीभ्यामिति वपाश्रवणीभ्याम् अन्वारभत इत्यनो आरभते तद् न इव अन्वारभ्यमित्यनो आरब्धं न इव अनन्वारभ्यमित्यननो आरब्धम् उपाप्रेति ईश्याहोतः हव्या देवेभ्यः इति आह इषितं हि कर्म क्रियते रेवतीः यज्ञपतिमिति यज्ञं क्रियतेति प्रियाधा येति विसदा इति आह यजोः एव एतत् अग्निना पुरस्तात् येति रक्षसाम् अपहत्य इत्यपहत्यै पृथिव्याः सम्रज इति प्रजाः पाहि इति बर्हिः उपैति अस्यति अस्कन्दाय स्कन्दति तत् यत् बर्हिः स्कन्दति अथो इति बर्हिषदमिति बर्हिषदम् एव एनं करोति परा यदि वर्तते अध्वर्योः पशोः संज्ञप्यमानादिति ज्ञप्यमानात् पशुभ्य इति पशुभ्यः एव तत् नीति नृते आत्मनः अनावृष्टाय गच्छति श्रियं प्रेति पशो न आप्नोति यः एवं वेद पश्चाल्लोकेति पश्चात् लोकः वै एषा प्राची इत्युत आनीयते यद् पत्नीरमाते आताने आताना इति आदित्यस्य वै रश्मयः तेभ्यः एव नमः करोति अनर्वा प्रेतिः इति आह भ्रातृव्यः वै अर्वा भ्रातृव्यापनोत्या इति भ्रातृव्यापनुत्तिः घृतस्य कुल्याम् अन्विति सः प्रजयेति प्रजया सह राजः पोषेण इति आह आश्रमित्याश्रमो एव एतां येति शास्तेः आपादेवीः शुद्धायुव इति शुद्धायुवः इति आह यथा यजुरिति यथा यजोः एव एतत् वै आलब्धस्य प्राणानिति प्राणान् सुगृच्छति वा कृते येति प्यायतां प्राणैति ते येति प्यायतामिति आह प्राणेभ्य इति प्राणेभ्यः एव अस्या शुचं समयति सा प्राणेभ्य इति प्राणेभ्यः इति पृथिवीं सुखप्रेति इति नीति नयति अहोरात्राभ्यामित्यः रात्राभ्याम् एव पृथिव्यै सुजं समयति ओषधे त्रायस्व तदिदैति स्वाधिरे मायनं हिगंसिः इति आह वज्रा वै स्वदितिरिति स्वाधितिः शान्तिः आर्षतः यदि चरे मध्यतः हि मनुष्याः शिरस्सिनो यदि क्षति अनोदिनो हि मनुष्याः आच्छन्ति व्यावृत्या इति वे आवृत्यै
रक्षसां भागः असि इति सविमतः बर्हिः अत्वा अपेति अस्यति अस्मायेव रक्षाकंसि निरवदयत इति निः अवदयते इदम् अहं रक्षः अधमं तमहानयामि या अस्मान् द्वेष्टियं च वयं दृष्मः इति द्वौ वा पुरुषौ यं च एव द्वेष्टियः च येन द्वेष्टि तौ उभवौ अधमं तमहानयति इति वपामुदिति घिरतीच्छते यजते यते पुत्रञ्जादित्युपादृञ्जात् रुद्रः अस्य पशून् घातुकः स्याते यते न उपदृञ्जादित्युपादृञ्जात् अयथा स्याते अन्यया उपदृणतीत्युपादृणति अन्यया घृतेन जावा पृथिवी इति जावा पृथिवी प्रेति ओन्वाथामिति आह जावा पृथिवी इति जावा एव रसेन अनक्ति अच्छिन्नः सुवीर इति सुवीरः इति आयतायजुरिति यथा यजो एव एतत् क्रूरम् इव वै एतत् करोति यते वपा उत्थिरतीत्युत्थिरति उरो अन्तरिक्षम् अन्विधिः इति आह शान्तिः प्रेति वै एषः अस्मात् लोकात् जपते यः पशुं मृत्यवे नियमानम् अन्वारभतगित्यनो आरभते वपाश्रवणि इति वपाश्रवति पुनः अन्वारभतगित्यनो आरभते अस्मिन् एव लोके प्रतीति तिष्ठति अग्निना पुरस्तात् येति रक्षसाम् अपहत्य इत्यपहत्ति असो इति देवताः एव हव्येन अन्विति न अन्तमम् अङ्गारम् अदिति हरेत् यत् अन्तमम् अङ्गारम् अधिहरेदित्यधि हरेत् देवताः अदिति मन्येत वायो इति विधिः स्वगानामिति तस्मात् भक्ता इति विभक्ताः शोकाः अपेति भज्यन्ते अग्रं वै एतत् पशूनां यत् वपा अग्रम् ओषधीनां बर्हिः एव अग्रमिति अर्थयति अथ इति ओषधीयो एव पशून् प्रतीति स्थापयति स्वाहा कृतेभ्यः स्वाहा कृतेभ्यः प्रेति इति यज्ञस्य समिष्ट्या इति प्राणापानो वै एतौ पशूनां यत् पृषदाज्यमिति पृषते आज्यम् आत्मा वपा पृषदाज्यमिति पृषते आज्यम् अभिघार्येत्यभिघार्य वपाम् अभीति धारयति आत्मन् एव पशूनां प्राणापानामिति प्राणापानौ दधाति स्वाहा ऊर्ध्वनभसमित्युक्त्वा मारुतं गच्छतम् इति आह ऊर्ध्वनभायित्युक्त्वा स्मा मयि मारुतः देवानाम् अपाश्रवणि इति प्रेति हरति तेन एव येने इति प्रेति हरति विशोचि इति प्रेति हरति तस्मात् विश्वञ्चौ प्राणापानाविति प्राणा अपानौ पशौ आलभ्येत्य आलभ्य पुरोडासं निरति वपति समेधमिति सा एव येन येति लभते एवपयाजत्येति प्राजर्या पुरोडासेना प्रेति चरति ऊर्ध्वै पुरोडासः एव पशूनां मध्यतः दधाति अथो इति पशोः एव छिद्रम् अपीति दधाति पृषदाज्यस्येति पृषते आज्यस्य उपहत्येत्युपाहत्य त्रिः पृच्छति शतम् हवीः समितः इति त्रिषत्या इति त्रिसत्याः हि देवाः यः असृतं श्रुतम् आह सहायेन सा प्राणापानाविति प्राणापानौ वै एतौ पशूनां यत् पृषदाज्यमिति पृषते आज्यं पशोः खलु वै आरब्धस्येत्यालब्धस्य हृदयम् आत्मा अभिसमिति एति यत् पृषदाज्येनेति पृषते आज्येन हृदयम्
अभिकारयतीत्यभिकारयति आत्मन् एव पशूनां प्राणापानामिति प्राणापानौ ददाति पशुना वै देवाः स्वर्गमिति सुभागम् लोकम् आयन्ते अमन्यन्तास्याः नः अन्वा भविष्यन्ति जनो भविष्यन्ति इति तस्य शिरः छित्त्वा मेधं प्रेति अक्षारयन्ते सः वृक्षः भवति तदे वृक्षस्य वृक्षत्वमिति वृक्षात्वं यदे वृक्षशाखेति वृक्षशाखा उत्तरबर्हिरित्युत्तरबर्हिः भवति समेधस्येति समेधस्य एव पशोः अवेति जति पशौ वै क्रियमाणं रक्षांसि अन्विति यजन्ते अन्तरायोपं च आहवनीयमित्याहवनीयं च हरति रक्षसापहत्यागित्यपहत्ये हत्ये पशोः वै आलब्धस्येत्यालब्धस्य मनः ग्रामति मनोदाये हविषः वरीयमानस्येत्यवादीयमानस्यान्विति ब्रूहीति आह मनः एवास्य अवेदिरुन्धे एकादशावदानानीत्यवदानानि अवेति स वै पशोः प्राणा इति प्राणाः आत्मा एकादशः यावान् एव पशुः तस्य अवेति यदि हृदयस्य अवेति अवेति यदि अथ जिह्वायाः अथ वक्षसः यद् वै हृदयेन गच्छतीत्यपि गच्छति तद् जिह्वया वदति यद् जिह्वया वदति तद् उरसः अधिनिरते वदति एतद् वै पशोः यथा पूर्वमिति यथा पूर्वं यस्य एवम् अवदायेत्यवदाय यथा काममिति यथा कामम् उत्तरेषामित्युत्तरेषाम् अवद्यते वाच्यते यथा पूर्वमिति यथा पूर्वम् एव अस्य पशोः अवत्तं भवति मध्यतः कुदस्य अवेति मध्यतः हि प्राण इति प्राणः उत्तमस्येत्युत्तमस्य अवेति उत्तम इत्युत्तमः हि प्राण इति प्राणः यदि इतरम् उभयम् एव अजामि जायमानः वै ब्राह्मणः त्रिभिर्णवेत्रणवा जायते ब्रह्मचर्येनेति ब्रह्मचर्येण ऋषिभ्य इत्यर्षिभ्यः यज्ञेन देवेभ्यः प्रजयेति प्रजया पितृभ्य इति पितृभ्यः एषः वै अनृणः यः पुत्री यज्वा ब्रह्मचारी वासीति ब्रह्मचारी वासी तद् अवदानैरित्यवा दानैः एव अवेति जगते तद् अवदानानामित्यवदानाम् अवदानत्वमित्यवदानात्वं देवासुरा इति देवासुराः संयत्ता इति संयत्ताः आसन्ने ते देवाः अग्निम् अब्रुवन्ने त्वया वीरेण असुरान् अभीति भवेम इति सः अब्रवीत् वरं वृणैः पशोः उद्धारमित्युद्धारम् उदति हरैः इति सहायतम् उद्धारमित्युद्धारम् उदिति अहरतादोः पूर्वार्धस्येति पूर्वार्धस्य कृतं मध्यतः श्रोणिं जगनार्धस्येति जगदार्थस्य तथा देवाः भवन् परेति असुराः यदि त्र्यङ्गानामिति त्र्यङ्गानां समवज्यति अवज्यति भ्रातृव्या विभूत्या इति भ्रातृव्या अभिभूतिः भवति आत्मना परेति यस्य भ्रातृजः भवति अक्षया अवेति यदि तस्मात् अक्षया पशवः अङ्गानि प्रेति हरन्ति प्रतिष्ठित्या इति प्रतिष्ठित्यै
पशुषु पार्श्वेन वसा होममिति वसा होमं प्रेति यौति मध्यं वै एतत् पशूनां यत् पार्श्वं तसः एषः पशूनां यत् वसा यत् पार्श्वेन वसा होममिति वसा होमं प्रयोदीति प्रायोदि मध्यतः एव पशूनां रसं दधाति गृह्णन्ति वै एतत् पशुं यत् संज्ञापयन्तीति ज्ञापयन्ति ऐन्द्रः खलु वै देवतया प्राण इति प्राणः ऐन्द्रः अपान इत्यपानः ऐन्द्रः प्राण इति प्राणः अङ्गे अङ्ग इत्यङ्गे अङ्गे नेति तेज्यते इति आह प्राणापानाविति एव पशुषु दधाति देव त्वष्टः भूरि ते सकं समिति संयेतु इति आह त्वष्ट्राः हि देवतया पशवः विशुरूपा इति विशुरूपा यत् स लक्ष्मण इति स लक्ष्मणः भवत्स इति विशुरूपा इति विशुरूपा स लक्ष्मण इति स लक्ष्मणः एतर्हि भवन्ति देवत्रेति देव यन्तम् अवत्सखायः अन्विति त्वा माता पितरः मदन्तो इति अनुमतमित्यनुमतं एव येनं मात्रा पित्रा स्वर्गमिति सुभागं लोकम् अद्धर्च इत्यर्थर्चे वसा होममिति वसा होमं जुहोति असौ वै अर्धर्च इत्यर्थर्चः इयम् अर्धर्च इत्यर्थर्चः इमे इति एव रसेन अनक्तीति सः जुहोतीति सः एव रसेन असो इति दिग्भ्य इति दिग्भ्यः एव ऊर्जं रसम् अवेति रुन्धे प्राणापानौ वै एतौ पशूनां यते पृषदाज्यमिति पृषते आज्यं वानस्पत्याः खलु वै देवतया पशवः यते पृषदाज्यस्येति पृषते आज्यस्य उपहत्येत्युपहत्या आहा वनस्पतये अन्विति ब्रूहि वनस्पतये प्रेति इति प्राणापानाविति प्राणापानौ एव पशुषु दधाति अन्यस्य समवत्तमिति समवत्यतीति अवत्यति तस्मात् नानारूपा इति नानारूपाः पशवः योष्णा उपेति तथा वै एषा पशूनां यत् योः रसम् एव पशुषु दधाति इडा उपेति क्वयते पशवः वै इडा चतुः उपेति क्वयते चतुष्पाद इति चतुःपादः हि पशवः यं कामयेत पशुः स्यात् इति अमेदः कं तस्मै येति दद्यात् मेदो रूपा इति मेदः रूपः वै पशवः रूपेण एव पशुभ्य इति पशुभ्यः निर्ति भजति अपशुः एव भवति यं कामयेत पशुमान् इति पशुमान् स्यात् इति मेदस्वते तस्मै येति मेदो रूपा इति मेदः रूपः वै पशवः रूपेण एव अस्मै पशून् अवेति रुन्धे पशुमान् इति पशुमान् एव भवति प्रजापतिरिति यज्ञम् असृजत सः आज्यं पुरस्तात् असृजत पशुं मध्यतः पृषदाज्यमिति पृषते आज्यं पश्चात् तस्मात् आज्येन प्रयाजा इति प्रयाजाः इत्यन्ते पशुना पृषदाज्येनेति पृषते आज्येन अनुयाजा इत्यनुयाजाः तस्मात् एतत् मिश्रम् इव पश्चात् सृष्टमिति पश्चात् सृष्टं हि एकादश अनुयाजानित्यनुयाजान् यजति दश वै पशोः प्राणा इति प्राणाः यावान् एव पशुः तम् अन्विति पशुं यते ज्ञापयन्तीति ज्ञापयन्ति प्राणापानाविति प्राणापानौ खलु वै एतौ पशूनां यते पृषदाज्यमिति पृषते आज्यं यत् पृषदाज्येनेति पृषते आज्येन अनुयाजानित्यनुयाजान् यजति प्राणापानाविति प्राणापानौ एव पशुषु दधाति
यज्ञेन वै प्रजापतिरिति प्रजापतिः प्रजा इति प्राजाः असृजताताः उपयद्भिरित्युपयत् एव असृजता यत् उपयज इत्युपायजः उपयजतीत्युपायजति प्रजा इति प्राजा एव तद् यजमानः सृजते जघनार्थादिति जघनार्थात् अवेति जति जघनार्थादिति जघनार्थात् हि प्रजा इति प्राजाः प्रजायन्त इति प्राजायन्ते सविमतः अवेति जति सविमतः हि प्रजा इति प्राजाः प्रजायन्त इति प्राजायन्ते असम्भिन्दन् नित्यसंभिन्दन् अवेति जति प्राणानामिति प्राणानाम् असम्भेदायेत्यसंभेदाय न पर्यावर्तयतीति आवर्तयते यत् पर्यावर्तयेदिति पर्यावर्तयेत् उदावर्तय उदावर्तः प्रजा इति प्राजाः ग्राहुकः समुद्रं गच्छ स्वाहा इति आहारेतः तत् दधाति अन्तरिक्षं गच्छ स्वाहा इति अन्तरिक्षेण एव प्रजा इति प्राजाः प्रेति जनयति अन्तरिक्षं हि अन्विति प्रजा इति प्राजाः प्रजा सवितारं गच्छ स्वाहा इति सवितृप्रसूत इति सवितृप्रसूतः एव अस्मै प्रजा इति प्राजाः प्रेति जनयति अहोरात्रे इत्यहरात्रे गच्छ स्वाहा इति अहोरात्राभ्यामित्यः रात्राभ्यामेव अस्मै प्रजा इति प्राजाः जनयति अहोरात्रे इत्यः रात्रे हि अन्विति प्रजा इति प्राजाः प्रजायन्त इति प्राजायन्ते मित्रावरुणाविति मित्रावरुणो गच्छ स्वाहा इति प्रजासु एव प्रजातास्विति प्राजातासु प्राणापानाविति दधाति सोमं गच्छ स्वाहा इति सौम्याः हि देवतया प्रजा इति प्राजाः गच्छ स्वाहा इति प्रजा इति प्राजाः एव यज्ञयाः करोति छन्दागंसे इति पशवः वै छन्दागंसे पशून् एव द्यावा पृथिवी इति द्यावा पृथिवी गच्छ स्वाहा इति प्रजा इति प्राजाः एव प्रजाता प्राजाताः द्यावा पृथिवीभ्याम् उभयतः परिति गृह्णाति नभः दिव्यां गच्छ स्वाहा इति प्रजाभ्य इति प्राजाभ्यः एव प्रजाताभ्य इति प्राजाताभ्यः वृष्टिं नीति यच्छति अग्निं वैश्वानरं गच्छ स्वाहा इति प्रजा इति प्राजा एव प्रजाता इति प्राजाताः अस्यां प्रतीति स्थापयति प्राणानामिति प्राणानां वै एषः अवेतीज्यति अवज्यतीत्यवज्यति कुतस्य मनः मेहादि गच्छ इति प्राणानिति एव यथा स्थानमिति यथा स्थानम् उपेति पशोः वै आलब्धस्येत्यालब्धस्य हृदयं सुकृच्छति सा हृदयशूलमिति हृदया शूलम् अभिसमिति येति यत् पृथिव्यां हृदयशूलमिति हृदया उद्वासयेदित्युत वासयेत् पृथिवीं शुचा अर्पयेत् यत् अक्षित्यपशु अपः शुचा अर्पयेत् शुष्कस्य च आर्द्रस्य च सन्धाविति सन्धौ उदिति वासयति उभयस्य शान्त्यं दृश्यात् तां ध्यायते शुचाय वायेन अर्पयति देवाः वै यज्ञम् आग्नेध्रयित्याग्नेध्रेवीति अभजन्त तदा यद् अत्यधिष्यतेत्यति अशिष्यत तद् अब्रुवन् वदतु नूनः इदम् इति वसति वरीणां वसति वरीत्वमिति वसति वरीत्वौ तस्मिन् प्रातः न समिति अशक्तवत् तद् अप्सित्य पशु प्रेति अवेशयन् ताः अभवन् वसति
वसदेवरेः गृह्णाति यज्ञः वै वसदेवरेः यज्ञम् एव आरभ्येत्यारभ्य गृहीत्वा उपेति वसति यस्य गृहीताः अभीति निम्रोचेति अनारभ्य इत्यनारब्धः अस्य यज्ञः स्यात् यज्ञम् इति छिन्द्याते ज्योतिष्या वा गृह्णीयात् हिरण्यं वा एव गृह्णाति या वा ब्राह्मणः बहुयाजीति बहुयाजी तस्य कुम्भ्यानां गृह्णीयाते सः हि गृहीत वसदेवरेक इति गृहीत वसदेवरेकः वसदेवरेः गृह्णाति वसवः वै वसदेवरेः वसोन एव आरभ्येत्यारभ्य गृहीत्वा उपेति वसति यत् अन्वीपं तिष्ठन् गृह्णीयात् निर्मार्गुका इति मार्गुकाः अस्माद् वसवः स्युः प्रदीपं तिष्ठन् गृह्णाति प्रतिरुध्येति प्रतिरुध्य एव वसोन गृह्णाति इन्द्रः वृत्रम् आनेतः अपः अभीति अम्रियतातासाः यज्ञम् तदेवमिति सा देवम् आसीत् तत् अधीति अमुच्यताः वहन्ति अभवन् वहन्ति न याः एव मेध्याः यज्ञाः तदेव इति सा आपातासामेव गृह्णाति न अन्तमाः वहन्ति अतीति याति यत् अन्तमा वहन्ति अतीयादित्यति यात् यज्ञम् अतीति मन्येत न स्थावराणां गृह्णीयात् वरुणगृहीता इति वरुणगृहीताः वै स्थावराः यत् स्थावराणां गृह्णीयात् वरुणेन अस्य यज्ञम् प्राहयेते यद् वै दिवा भवति अपः अहः प्रेति विशति तस्मात् ताम्राः अपः दिवा ददृश्रे यत् नक्रं भवति अपः अहः प्रेति विशति तस्मात् चन्द्राः अपः नक्रं ददृश्रे छायाये च आतपतैत्या तपतः च सन्धाविति गृह्णाति अहोरात्रयोरित्यः रात्रयोः एव अस्मै वर्णं गृह्णाति अविष्मदेः इमाः आपः इति आविष्टदानामिति हरिः गतानामेव गृह्णाति अविष्माने अस्तु रोचनो शोभनशोभमान कल्याणः చుట్టరికములు ఈడు జోడులాయెను మీ ఎట్టి చుట్టరికములు వేడుకతో నీవు నీకే వెలసి తిరిపుడు ఈడు జోడులాయెను మీ ఎట్టి చుట్టరికములు వేడుకతో నీవు నీకే వెలసి తిరిపుడు ఈడు జోడులాయెను మీ ఎట్టి చుట్టరికములు పిలుచుక వచ్చి
వచ్చి నీకు పీట వెట్టి విడమిచ్చి చెలివిన్న పములెల్లా చేసుకొనేను పిలుచుక వచ్చి నీకు పీట వెట్టి విడమిచ్చి చెలివిన్న పములెల్లా చేసుకొనేను చలరేగి నీవు నట్టె చిత్తము కరగి ఆకె తలపులో మెలగేవు తగు మీ ఇద్దరికి చలరేగి నీవు నట్టె చిత్తము కరగి ఆకె తలపులో మెలగేవు తగు మీ ఇద్దరికి ఈడు జోడులాయెను మీ ఎట్టి చుట్టరికములు వేడుకతో నీవు నీకే వెలసి తిరిపుడు ఈడు జోడులాయెను మీ ఇట్టి చుట్టరికములు వినయాలు నీకు చేసి విందులెట్టి తమిరేచి చెనకి నిన్నొడబాటు చేసుకొనేను వినయాలు నీకు చేసి విందులెట్టి తమిరేచి చెనకి నిన్నొడబాటు చేసుకొనేను సనవిచ్చి నీ వందుకు సంతోషించి మరి ఈకె కను సన్న మెలగేవు కంటిమి మీ పొందులు సనవిచ్చి నీ వందుకు సంతోషించి మరి ఈకె కను సన్న మెలగేవు కంటిమి మీ పొందులు ఈడు జోడులాయెను నీ ఇట్టి చుట్టరికములు వేడుకతో నీవు నీకే వెలసి తిరిపుడు ఈడు జోడులాయెను మీ ఇట్టి చుట్టరికములు పరపుపై పెట్టి నీకు పాదాలొత్తి బత్తి చూపి సిరుల కాగిటలోను చేసుకొనేను పరపుపై పెట్టి నీకు పాదాలొత్తి బత్తి చూపి సిరుల కాగిటలోను చేసుకొనేను అరిది శ్రీ వెంకటేశాలమేలు మంగ ఈకె సరవినే మెలగేవు సమము మీ తలపు హరిది శ్రీ వెంకటేశాలమేలు మంగ ఈకె సరవినే మెలగేవు సమము మీ తలపు ఈడు జోడులాయెను మీ ఇట్టి చుట్టరికములు
शुक्राणामिति सा शुक्राणामेव गृह्णाति अनुष्टुभेत्यनो शुभा गृह्णाति वाग् वै अनुष्टुभित्यनोष्टुभे वाचा एव येनाः सर्वया गृह्णाति चतुष्पदये चतुःपदयाः ऋचा गृह्णाति त्रिसाधयति सप्तासमिति पद्यन्ते सप्तपदेति सप्तापदाः चक्वरी बसवः चक्वरी बसून् एव अवेति रुन्धे अस्मै वै लोकाय येति धीयते अमुष्मै आहवनीय इत्याहवनीयः यत् गार्हपत्यगिति गार्हपत्ये उपसादयेदित्युपसादयेत् अस्मिन् लोके पशुमानिति पशुमान् स्यात् यत् आहवनीय इत्याहवनीये अमुष्मिन् लोके पशुमानिति पशुमान् स्यात् उभयोः उपेति साधयति उभयोः एव येनं लोकयोः पशुमन्तमिति पशुमन्तं करोति सर्वतः परीति हरति रक्षसामपहत्य इत्यपहत्यैः इन्द्राग्नियोरिति इन्द्राग्नियोः भागधेयेरिति भागाधेयैः इति आहागधायजुरिति यथायजो एव एतत् अग्निध्र इत्याग्नि इद्रे उपेति वासयति एतदेव यज्ञस्य अपराजितमित्यपराजितं यद् आग्नेयध्रमित्याग्नेयध्रौ यद् एव यज्ञस्य अपराजितमित्यपराजितं तत् एव येनाः उपेति वासयति यतः खलु वै यज्ञस्य विदधस्येति न क्रियते तद् अन्विति यज्ञं रक्षाकंसि अवेति चरन्ति यद् वहन्ति न गृह्णाति क्रियमाणम् एव तद् यज्ञस्य दये नोचारायेत्यननो अवचाराय नहि एताः ईलयन्ति इति तृतीया सवनात् परीति शेरे यज्ञस्य सन्तत्या इति सन्तत्ते ब्रह्मवादिन इति ब्रह्मवादिनः वदन्ति सा तु वै अध्वर्युः स्यात् यः उपावहरन्नित्युप अवहरन् सर्वाभ्यः देवताभ्यः उपावहरेदित्युप अवहरेत् इति कृते त्वा इति आह मनुष्येभ्यः एव एतेन करोति मनसे त्वा इति आह पितृभ्यः इति पितृभ्यः एव एतेन करोति दिवे त्वा सूर्याय त्वा इति आह देवेभ्यः एव एतेन करोति एतावती वै देवताः ताभ्यः एव येनं सर्वाभ्यः उपावहरतीत्युप अवहरति पुरावाचः प्रवदितोरिति प्रावदितोः प्रातरनुवाकमिति प्रातः अनुवाकम् उपाकरोतीत्युपाकरोति यावती एव वाक्कविताम् अवेति रुन्धे अपः अग्रे अभिव्याहरतीत्यभिव्याहरति यज्ञः वै आपः यज्ञम् एव अभीति वाचोः वीति सृजति सर्वाणि छन्दागंसि अन्विति आपसवः वै छन्दागंसि पशून् एव वेति रुन्धे गायत्र्या परीति दध्याते दृष्टुभा इन्द्रियकामस्येति इन्द्रियकामस्य जगत्या पशुकामस्येति पशुकामस्य अनुष्टुभेत्यनुष्टुभा प्रतिष्ठाकामस्येति प्रतिष्ठाकामस्य पञ्चा यज्ञकामस्येति यज्ञकामस्य विराजेति विराजान्नकामस्येत्यन्नकामस्य शृणोतु अग्निः समिधेति संहिताहवमे इति आह सवितृप्रसूत इति सवितृप्रसूतः एव देवताभ्यः निवेद्येति निवेद्य अपहाच्छायेति अपहायिष्याहोतः इति आहाषितं हि कर्म क्रियते मैत्रावरुणस्येति मैत्रावरुणस्य चमसा अध्वर्यविति चमसा अध्वर्यो येति द्रव इति आह मित्रावरुणाविति
मित्रा वरुणो वै अपाम्नेतारो ताभ्याम् अच्छायेति देवी आपः अपां नपाते इति देवायेनाः निष्क्रियेति निःक्रिया गृह्णाति अथो इति हविष्कृतानामिति हविः कृतानाम् एव अभिकृतानामित्यभिकृतानां गृह्णाति कार्षिः असीति आह समरम् एव आसाम् अपेति प्रापयति समुद्रस्य वः क्षेत्यै उदिति नये इति आह तस्मात् अर्यमानाः प्रीयमानाः आपः न क्षीयन्ते योनिः वै यज्ञस्य चात्मानं यज्ञः वसति वरेः होत्रचमसमिति होत्रे च मैत्रावरुणचमसमिति मैत्रावरुणचमसं च सग्रस्पस्येति संवत्सरस्य वसति वरेः व्यानयतीति आनयति यज्ञस्य स योनित्वायेति स योनित्वाय अथो इति स्वात् एव येनाः योनेः प्रेति जनयति अध्वर्यो इति अवेः अपाः इति आह उदायीम् अनन्नं होदायिमाः वस्य इति वावाय तत् आह मयित्यग्ने सोमा जुहोति यत् परिधाविति परिधौ निति यदि अधिरात्र इत्यधिरात्राः यजो वदन्ने प्रेति पद्यते यज्ञक्रतूनामिति यज्ञक्रतूनाव्यावृत्या इति वि आवृत्यै उत्तमाञ्जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् स्वाहा महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् स्वाहा
మంచి జానతనపు మాటలనిల్ల మెరసి తిరిగదే అలమేలు మంగా తరితోడ మంచి జానతనపు మాటలనిల్ల మెరసి తిరిగదే అలమేలు మంగా తిరగొలని పతికి తెల్లని నవ్వులు చల్లి తిరగొలని పతికి తెల్లని నవ్వులు చల్లి అరచేతి మణి विना वेङ्कटेशं ननाथो ननाथः सदा वेङ्कटेशं स्मरामि स्मरामि हरे वेङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ